जय आरती साई तुम्हारे प्राणनाथ रघुनाथ मुरारे ब्रह्मानंदं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं साईनाथं त्रिगुणरहितं सद्गुरुं त्वां नमामि हृदम्बुजे कर्णिकमध्यसंस्थं सिद्धासने संस्थित दिव्यमूर्तिः ध्यायेद्गुरुं चन्द्रकलाप्रकाशं सच्चित्सुखाभीष्टवरप्रदानं चन्द्रकान्तमणिसन्निभदेहं वन्द्यमानचरणं मुनिवृन्दैः शुभ्रवस्त्रवलितं लघुदण्डं चिन्तयामि सततं गुरुसायीं येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः साईनाथकृतं त्वेतत् को नु कुर्याद्विनेश्वरम् दैवाधीनं जगत्सर्वं मंत्राधीनं तु दैवतं तन्मन्त्रं सायिनोधीनं साईशो मम देवता अवतारा ह्यसंख्येयाः हरे सत्त्वनिधेर्द्विजाः ऋषयो मुनयो देवाः मनुपुत्रा महौजसः कला सर्वे हरेरेव सप्रजापतयस्तथा ये ते चांशकलाः पुंसः कृष्णस्तु भगवान् स्वयं इंद्रारिव्याकुलं लोकं मृडयन्ति युगे युगे यद्यद्विभूतिमत्सत्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंश संभवम् येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति निश्चितम् स वा अयं ब्रह्म महद्विमृग्य कैवल्य निर्वाण सुखानुभूतिः प्रियः सुहृद्वः खलु साईदेवः आत्मार्हणीयः विधिकृत गुरुश्च एतावानेव मनुजैः योगनैपुण्यबुद्धिभिः स्वार्थः सर्वात्मना ज्ञेयः यत्परात्मैकदर्शनम् एतावानेव लोकेऽस्मिन् पुंसः स्वार्थः परस्मृतः एकान्तभक्तिः साईशे यत्सर्वत्र तदीक्षणं यच्च किञ्चित् जगत्सर्वं दृश्यते क्षीयतेऽपि च अन्तर्बहिश्च तत्सर्वं व्याप्य साई हरिस्थितः अथेह धन्या भगवन्त इत्थं यत्साई देवेऽखिललोकनाथे कुर्वन्ति सर्वात्मकमात्मभावं न यत्र भूयः परिवर्त उग्रः वदनं मधुरं वचनं मधुरं हसितं मधुरं चरितं मधुरं नयनं मधुरं स्मरणं मधुरं मधुराधिपतेरखिलं मधुरं निरपेक्षं मुनिं शान्तं निर्वैरं समदर्शिनम् अनुव्रजाम्यहं साईं पूतस्तत्पादधूलिभिः तव यशो जगच्छोकनाशनं तव कथामृतं प्रीतिदायकं स्मितसुखेक्षितं चन्द्रवन्मुखं मृदुकरोत्पलं लोकमङ्गलं तव गुणालयं नाम पावनं कलिमलापहं कीर्तयन्ति ये भवभयक्षयं तापतापिताः मुहुरहो जनाः संसरन्ति नो ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं श्रद्धया यजते योन्यं देवं मद्भक्तयेव सः इत्थमुक्तः स गोपालः सायिरूपेण रक्षति सर्वाकारो भगवान् उपास्यते येन येन भावेन तं तं भावं भूत्वा चिन्तामणिवत् समभ्येति नास्ति साई समो देवः नास्ति बाबा समागतिः प्रत्यक्षं भगवान् विष्णुः गंगा यस्य पदोद्भवा शीर्डिं त्रिलोके बत भूरिभागा लोकं पुनाना मुनयोऽत्र यान्ति यस्यां तु साई वसतीति साक्षात् गूढं परब्रह्म मनुष्यलिङ्गम् अहो भाग्यं शिर्डी निकटवर्तिनां यन्मित्रं परमानन्दं पूर्णं ब्रह्म सनातनं पुत्राः सहस्रशः सन्ति यस्य भार्या न विद्यते वासार्थं न गृहं यस्य महाराजस्य निश्चितम् शीर्डिस्थोऽपि न शीर्डिस्थः ह्यशरीरी शरीरभाक् गृहीतापि न गृह्णन्ति न मुक्त्वापि सुपोषितः मधुरं साई ते नाम मधुरं रूपमस्ति ते रूपनामरसज्ञास्ते रूपं स्तीर्त्वा परं लभेत्
मधुमधुरं दधिमधुरं द्राक्षा मधुरा सीतापि मधुरैव मधुरादपि मधुरतरं मद्वारकानाथ सुगीतम्। साई प्रेमरसज्ञानम् आहारोऽपि न रोचते साई रामपदाश्लिष्टा हृष्टास्तुष्टा वदन्ति तं यत्त्वया सह सस्वर्गः यत्त्वया निरयो विना। षष्टिवर्षसहस्राणि काशीवासेन यत्फलं तत्फलं निमिषार्धेन साई प्रेम्णा लभेत् ध्रुवम्। साईशः कल्पवृक्षोऽसौ कामधेनुस्तथैव च चिन्तामणिश्च साईशः साई नाम जपेत् सदा। गंगा पापं शशीतापं दैन्यं कल्पतरुस्तथा पापं तापं च दैन्यं च हन्ति साई गुरोः कृपा। वित्तं वैश्रवणादिच्छेत् मोक्षमिच्छेद् महेश्वरात् आरोग्यं भास्करादिच्छेत् सर्वं साई पदाश्रयात्। चिन्तामणिर्लोकसुखं सुरेन्द्रस्वर्गसम्पदं ददाति वै गुरुः प्रीतः वैकुण्ठं योगिदुर्लभं। गोकोटिदानं ग्रहणेषु काशी प्रयाग गङ्गाच्युतकल्पवासः। यज्ञायुतं मेरुसुवर्णदानं साईश नाम्ना न कदापि तुल्यं। किं तस्य दानैः किं तीर्थैः किं तपोभिः किमध्वरैः यो नित्यं ध्यायते साई चरणं मनसि स्थितं। जन्मान्तरसहस्रेषु तपोध्यानसमाधिभिः नराणां क्षीणपापानां साई भक्तिः प्रजायते। जयतु जयतु मन्त्रं जन्मसाफल्यमन्त्रं जननमरणभेदक्लेशविच्छेदमन्त्रं सकलनिगममन्त्रं सर्वशास्त्रैकमन्त्रम् अखिलसुजनमन्त्रं साई साईति मन्त्रं। श्रीनाथ नारायण वासुदेवा श्रीकृष्णभक्तप्रिय साईनाथ जिह्वे पिबस्वामृतमेतदेव गोविन्द दामोदर माधवेति। श्रीपद्मनाभाच्युतचक्रपाणे श्रीरामपद्माक्ष हरे मुरारे जिह्वे पिबस्वामृतमेतदेव गोविन्द दामोदर माधवेति। अनंत साईश मुकुंद कृष्ण गोविन्द दामोदर माधवेति। वक्तुं समर्थोऽपि न वक्ति कश्चित् अहो जनानां व्यसनाभिमुख्यं। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुः विष्णोश्च हृदयं शिवः। ईषदप्यन्तरं कृत्वा रौरवं नरकं व्रजेत् कस्यामपि एकस्यां मूर्तौ अनुरागमुत्कटं कृत्वा। एवं खलु जगदीशं सादरम् अनिशं निषेवध्वं। मुरारे वा पुरारे वा न बेहेदः पारमार्थिकः इत्थमुक्तस्य साईशः धियो यो नः प्रचोदयात्। महेश्वरे वा जगदाम् अधीश्वरे जनार्दने वा जगदन्तरात्मनि न वस्तुभेद प्रतिपत्तिरस्ति मे तथापि भक्तिस्तरुणेन्दुशेखरे। अन्तर्बहिश्च भक्तानामरिभिः पीडितात्मनाम् अहन्तादिनरीन् साई मोक्षदाता हनिष्यति। न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां साईशे हृदि संस्थिते। अभिवादनशीलस्य नित्यं साईश सेविनः चत्वारि तस्य वर्धन्ते आयुः प्रज्ञा यशो बलं। शृण्वत श्रद्धया नित्यं गृणतश्च स्वचेष्टतम्। कालेन नातिदीर्घेण भगवान् विशते हृदि प्रविष्टः कर्णरन्ध्रेण स्वानां भावसरोरुहं धुनोति शमलं साई सलिलस्य यथा शरत्। धौतात्मा पुरुषः साई पादमूलं न मुञ्चति मुक्तसर्वपरिक्लेशः पान्थस्व शरणं यथा। सकलभुवनमध्ये निर्धनास्तेऽपि धन्याः निवसति हृदि येषां साई सद्भक्तिरेकां। हरिरपि निजलोकं सर्वथा विहाय प्रविशति हृदि तेषां भक्तिसूत्रोपनद्धः। यस्य साईश्वरो देवो भगवान् हृद्गतः सदा भक्त्या केवलया ज्ञानं धुनाति धान्तमर्कवत्। सायीनाथे भगवती भक्तियोगः प्रयोजितः जनयत्याशु वैराग्यं ज्ञानं यद् ब्रह्मदर्शनं। साई पादं गमिष्यामि तत्रैव निवसाम्यहम् इत्थं यस्य मतं नित्यं साई सायुज्यमाप्नुयात्।
साई स्मृतो हरसि पापमशेष नृणां स्वस्थैः स्मृतो मतिमतीव शुभां ददासि दारिद्र्ये दुःखे भयनाशकरस्त्वदन्यः सर्वोपकारकरणाय सदार्द्रचित्तः मनसा कर्मणा वाचा साईश स्मरणं हि चेत् तत्र तत्र कुरुक्षेत्रं प्रयागो नैमिषं वनं तत्रैव गंगा यमुना च वेणी गोदावरी सिन्धु सरस्वती च सर्वाणि तीर्थानि वसन्ति तत्र यत्रैव साईश कथा प्रसंगः साहानिस्तन्महच्छिद्रं सा चान्यजडमूढतां यन्मुहूर्तं क्षणं वापि साईनाथं न चिन्तयेत् अविस्मृतिः साई पदारविन्दयोः क्षिणोत्यभद्राणि च शन्तनोति सत्त्वस्य शुद्धिं परमात्मभक्तिं ज्ञानं च विज्ञानविरागयुक्तं साईशं यस्मरे नित्यं सर्वपापैर्विमुच्यते अंतकाले विमाने तं सायुज्यं साई नेष्यति साई साईति यो ब्रूयात् यत्र कुत्र वसन्तः मुच्यते सर्वपापेभ्यो वैकुण्ठं च स गच्छति विमानेन तु वैकुण्ठं मम भक्तं नयाम्यहं साईनाथः सतां मित्रः इत्थमुचे पुरन्दरं नाहं देहो न मे मृत्युः सर्वोऽहं पश्य मां सदा भक्तो मां स्मरते यत्र तत्र तिष्ठामि रक्षितुं ततस्तं म्रियमाणं तु काष्ठपाषाणसन्निभम् अहं स्मरामि मद्भक्तं नयामि परमां गतिं पुत्रभावेन सम्प्राप्तं न त्यजेयं कथञ्चन अहं तं सर्वकृच्छ्रेभ्यो रक्षाम्येतद्व्रतं मम अभावम् अन्नवस्त्राणां न मे भक्तगृहे भवेत् तस्य देहकुटुम्बार्थं व्याघ्रोऽहं पालने सदा सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः अन्तकाले च मामेव स्मरन् मुक्त्वा कळेवरं यः प्रयाति त्यजन् देहं स याति परमां गतिं तस्मात् सर्वेषु कालेषु मामनुस्मर कर्मसु मय्यर्पितमनो बुद्धिः मामे वैष्यत्य संशयं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैष्यसि उक्त्वैवम् आत्मानं मत्परायणः रक्षिष्ये सर्वतोऽहं त्वां सानुगं सपरिच्छदं सदा सन्निहितं गूढं भक्त्या मां द्रक्ष्यते भवान् इमं लोकं तथैवामुम् आत्मानमुभयायिनम् आत्मानमनुये चेह ये रायः पशवो गृहाः विसृज्य सर्वानन्यांश्च मामेवं विश्वतोमुखं भजन्त्यनन्यया भक्त्या तान् मृत्योरतिपारये सर्वाणि मध्यष्णतया भवद्भिः चराणि भूतानि सुता ध्रुवाणि सम्भावितव्यानि पदे पदे वो विविक्तदृग्भिः तदुहार्हणं मे अन्तर्देहेषु भूतानाम् आत्मास्मि हरिरीश्वरः सर्वं मध्यष्ण्यमीक्षध्वम् एवं वस्तुषिता ह्यहं साई सर्वेषु भूतेषु भगवानास्त ईश्वरः इति भूतानि मनसा कायैस्तैः साधु मानयेत् देहो देवालयः प्रोक्तः शिवो जीवः सनातनः त्यजेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत् एको देवः सर्वभूतेषु गूढः सर्वव्यापी सर्वभूतान्तरात्मा कर्माध्यक्षः सर्वभूताधिवासः साक्षी चेताः केवलो निर्गुणश्च अन्नाद्यादे संविभागः भूतेभ्यश्च यथार्हतः तेष्वात्मदेवता बुद्धिः कर्तव्या सुतरां नृषु अग्नौ गुरौ आत्मनि च सर्वभूतेष्वधोक्षजं भूतैः स्वधामभिः पश्येत् अप्रविष्टं प्रविष्टवत् सर्वभूतेषु यः पश्येत् भगवद्भावमात्मनः भूतानि भगवत्यात्मनि एष भागवतोत्तमः अथवां सर्वभूतेषु भूतात्मानं कृतालयम् अर्हयेद्दानमानाभ्यां मैत्र्याभिन्नेन चक्षुषां प्रत्युद्गम प्रश्रयणाभिवादनं विधीयते साधुमितस्सु मध्यमे प्राज्ञैः परस्मै पुरुषाय चेतसां
गुहाशयायैव न देहमानिने मनसैतानि भूतानि प्रणमेद्बहुमानयन् साईशो जीवकलयां प्रविष्टो भगवान् इति अहं भवान् न चान्यस्त्वं त्वमेवाहं विचक्ष्व भोः ननौ पश्यन्ति कवयः चित्रं जातुमनागपि यथा पुरुष आत्मानम् एकम् आदर्शचक्षुषोः द्विधा भूतम् अवेक्षेत तथैवान्तरमावयोः सत्त्वं विशुद्धं वसुदेव शब्दितं यदीयते तत्र पुमान् अपावृतः सत्त्वे च तस्मिन् भगवान् वासुदेवः यदोक्षजो मे मनसा विधीयते। जय साई जगन्नाथ जय पाप विनाशन जय साधु जनत्रात जय सर्वफलप्रद साईनाथ समस्त्राता न दृष्टो न व्याश्रुतः न तस्य प्राकृता मूर्तिः मां समेधोस्थि संभवा। साईं यः शरणं गच्छेत् शरणागतवत्सलं करस्थं तस्य कैवल्यं किमुतान्य विभूतयः भूटीयेन परित्रातः। मिरिकर् सप्तदंशतः पालिता भक्तवृन्दाश्च ससायी कापि नो गतः न विषादस्त्वया कार्यः साईशं ते करिष्यति वात्सल्यादभय प्रदानसमयात् आर्तार्तिनिर्वापणात् औदार्यादघशोषणादगणित श्रेयः पद प्रापणात् सेव्यः साई हरिस्तु सर्वजगतां ये ते हि तत्साक्षिणः चान्दोर्कश्च मिरीकरश्च नचने नार्के ह्यहेर्नूल्करः जितं ते पुण्डरीकाक्ष जितं ते विश्वमङ्गलाम्। माता वै साईनाथो मे मत्पिता साई देवराट् बान्धवा साई भक्ताश्च स्वदेशो भुवनत्रयं कः पण्डितस्त्वदपरं शरणं समीयात् भक्तप्रिया वृतगिरः सुहृदः कृतज्ञात् सर्वान् ददाति हि भवान् भजतोऽभिकामान् आत्मानमप्युपचयापचयो नयस्य पद्माकरं दिनकरो विकचं करोति चन्द्रो विकासयति कैरवचक्रवालं नाभ्यर्थितो जलधरोऽपि जलं ददाति सन्तः स्वयं परहितेषु कृताभियोगाः।